त्वत्सेवोत्कसौभरिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले ताक्ष्यं साक्षादैक्षताग्रे कदाचित् त्वदाहं तं सक्षुधं तृक्षसूनं मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले काळियः क्ष्वेलदर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तस्तद्दुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा विक्षताः क्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदासीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्धामग्रीष्मभीष्ममोष्मतप्ता गोपाला व्यापिबन् श्वेलतोऽयम् नश्यन् जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन्नच्युतत्वं दयाद्रः प्राप्योपान्दं जीवयामासि तद्राक् पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरके सर्वाङ्गेष्वित्युद्धिता गोपसङ्घाः दृष्टाग्रे त्वां त्वत्कृतं तद्विदन्त त्वामालिङ्गन् दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाक्षणेन स्फीतानन्दास्त्वां च दृष्टा पुरस्तात् द्रागाववृहुः सर्वतो हर्षबाष्पं व्यामुञ्जन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्दः काचिदानन्दमूर्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्दे त्युक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानभित्वं मुग्धापाङ्गैरस्तरोगां स्तनोषि तादृग्भूतस्वीतकारुण्यभूमा रोगात्पाया वायुगेहाधिवासा